श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपवस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद नः शृण्वन्नोतिभिश्यै जसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। सदाशिवसमारम्भा शङ्कराचार्यमध्यमा अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परा। ओम गणनाथ सरस्वती रवि शुक्र बृहस्पति पंचैतां संस्मरे नित्यं वेदवाणीं प्रवर्तये। ओम अथर्ववेदस्य पारायणं करिष्ये। अथर्ववेदस्य अन्योन्यसूक्तानि पारायणं करिष्ये। ओम अथ अथर्ववेदः। ओम अथ अथर्ववेदस्य सुकृतस्य लोकः सूक्तम्। ओम यदन्तरिक्ष्यं पृथिवीमुत दियायन मातरं पितरं वाजिहिंसिम अयन्दस्माद्गारः पत्यो नु अग्निरुदेन्नायादि सुकृतस्य लोकम्। भूमिर्मातादितीर्णो जनित्रं भ्रातान्तरिक्षमभि सस्त्यानः द्यौर्नः पिता पित्र्याच्छं भावते जामिमित्वा मावत्सि लोकम्। यत्रा सुहार्दः सुकृतो मदन्ति विहाय रोगं तन्वा अश्वाया अश्लोणा अंगैरहृता स्वर्गे तत्रापश्येम पितरौ च पुत्रात् विषाणापासान् विश्याध्यस्मत्य उत्तमा अधमा वारुणाये दुःस्वप्न्यं दुरितं निःश्वास्मदथा गच्छेम सुकृतस्य लोकम्। यद्दारुणे बध्यसे यच्च रज्ज्वां यद्भूम्या बध्यसे यच्च वाचा अयं तस्माद्गारः पत्यो न अग्निरुदन्नायाति सुकृतस्य लोकम्। उदगातां भगवती विद्रुतौ नाम तारगे प्रेहामृतस्य यच्छतां प्रेतु बद्धकमोचानम्। विजिहि स्वलोकं क्रोणुबन्धान् मुञ्चामि बद्धकम्। योऽन्यायव प्रच्येतो गर्भः पथः सर्वाम् अनुक्ष्य। अथ अथर्ववेदस्य तृतीयनाकः सूक्तम्। ओम एतं भागं परिददामि विद्वान् विश्वकर्मन् प्रथमजारुदस्य अस्माभिर्दत्तं जरसः परस्ताद् दच्छिन्नं तन्तुमनुसं चातारेम। ततं तन्तुमन्वेगे तरति येषां दत्तं पितृयायानेन अन्वन्धके ददातः प्रयच्छन्तो दातुं चेच्छिक्षां स्वर्ग एव। अन्वाराथेराभेथामनुसंराभेथामेतं लोकं श्रद्दधाना सचन्ते। यद्वां पक्वं परिविष्टमग्नौ दस्य गुप्ताये दम्पती संश्रायेथाम्। यज्ञयन्तं मनसा बृहन्तामन्वारोहामि तपसा सयोनिः। उपाहूता अग्ने जरसः परस्ताद् द्वितीये नाके
सदमादं मदेम शुद्धा पुता योषितो यज्ञायिमा ब्रह्मणां हस्ते सुप्रदक्षादयामि यत्कामइदमभिषिञ्चामि वोऽहमिन्द्रो मरुत्वान् सददात्तन्मे अथ अथर्ववेदस्य सौमनसं सूक्तम् ॐ एतं सधस्थाः परिवो ददामि यं वेशे बधीमा बहाजातवेदाः अन्वागन्ता यजमानस्वस्ति तस्मा जनीत परमेभ्यो मन् जानितस्मैनं परमेभ्यो मन् देवा सदस्ताविदलोकमत्र अन्वागन्ता यजमानस्वस्तिष्टापूर्तं स्म कृणुता विरस्मै देवाः पितरः पितरो देवाः यो अस्मि सो अस्मि सपचामि सददामि स यज्ञे सदत्तान्मायुषम् नागे राजन् प्रतिष्ठ तत्रैतत् प्रतिष्ठतु विद्धि पूर्तस्य नो राजन् सदेव सुमना भव हरिः ओम्।